श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। द्वितीयः सर्गः। निशागम प्रतीक्षा। निशागम प्रतीक्षा। ससागरमनाधृष्यं। ससागरमनाधृष्यं। अतिक्रम्य महाबलः। अतिक्रम्य महाबलः। ससागरमनाधृष्यं। ससागरमनाधृष्यं। अतिक्रम्य महाबलः। अतिक्रम्य महाबलः। त्रिकूटशिखरे लङ्कां। त्रिकूटशिखरे लङ्कां। स्थितां स्वस्थो ददर्शः। स्थितां स्वस्थो ददर्शः। त्रिकूटशिखरे लङ्कां। त्रिकूटशिखरे लङ्कां। स्थितां स्वस्थो ददर्शः। स्थितां स्वस्थो ददर्शः। ससागरमनाधृष्यं अतिक्रम्य महाबलः। त्रिकूटशिखरे लङ्कां स्थितां स्वस्थो ददर्शः। ततः पादपमुक्तेन। ततः पादपमुक्तेन। पुष्पवर्षेण वीर्यवान्। पुष्पवर्षेण वीर्यवान्। ततः पादपमुक्तेन। ततः पादपमुक्तेन। पुष्पवर्षेण वीर्यवान्। पुष्पवर्षेण वीर्यवान्। अभिवृष्टस्थितस्तत्र। अभिवृष्टस्थितस्तत्र। बभौ पुष्पमयो यथा। बभौ पुष्पमयो यथा। अभिवृष्टस्थितस्तत्र। अभिवृष्टस्थितस्तत्र। बभौ पुष्पमयो यथा। बभौ पुष्पमयो यथा। ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान्। अभिवृष्टस्थितस्तत्र बभौ पुष्पमयो यथा। योजनानां शतं श्रीमान्। योजनानां शतं श्रीमान्। तीर्त्वाप्युत्तमविक्रमः। तीर्त्वाप्युत्तमविक्रमः। योजनानां शतं श्रीमान्। योजनानां शतं श्रीमान्। तीर्त्वाप्युत्तमविक्रमः। तीर्त्वाप्युत्तमविक्रमः। अनिश्वसन् कपिस्तत्र। अनिश्वसन् कपिस्तत्र। नग्लानिम् अधिगच्छति। नग्लानिम् अधिगच्छति। अनिश्वसन् कपिस्तत्र। अनिश्वसन् कपिस्तत्र। नग्लानिम् अधिगच्छति। नग्लानिम् अधिगच्छति। योजनानां शतं श्रीमान् तीर्त्वाप्युत्तमविक्रमः। अनिश्वसन् कपिस्तत्र नग्लानिम् अधिगच्छति। शतान्यहं योजनानां। शतान्यहं योजनानां। क्रमेयं सुबहून्यपि। क्रमेयं सुबहून्यपि। शतान्यहं योजनानां। शतान्यहं योजनानां। क्रमेयं सुबहून्यपि। क्रमेयं सुबहून्यपि। किं पुनः सागरस्यान्तं। किं पुनः सागरस्यान्तं। संख्यातं शतयोजनं। संख्यातं शतयोजनं। किं पुनः सागरस्यान्तं। किं पुनः सागरस्यान्तं। संख्यातं शतयोजनं। संख्यातं शतयोजनं। शतान्यहं योजनानां क्रमेयं सुबहून्यपि। किं पुनः सागरस्यान्तं संख्यातं शतयोजनं। स तु वीर्यवतां श्रेष्ठः। स तु वीर्यवतां श्रेष्ठः। प्लवतामपि चोत्तमः। प्लवतामपि चोत्तमः। स तु वीर्यवतां श्रेष्ठः। स तु वीर्यवतां श्रेष्ठः। प्लवतामपि चोत्तमः। प्लवतामपि चोत्तमः। जगाम वेगवालङ्कां। जगाम वेगवालङ्कां। लङ्घयित्वा महोदधिं। लङ्घयित्वा महोदधिं। जगाम वेगवालङ्कां। जगाम वेगवालङ्कां। लङ्घयित्वा महोदधिं। लङ्घयित्वा महोदधिं। स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः। जगाम वेगवालङ्कां लङ्घयित्वा महोदधिं। शाद्वलानि च नीलानि। शाद्वलानि च नीलानि। गन्धवन्ति वनानि च। गन्धवन्ति वनानि च। शाद्वलानि। शाद्वलानि च नीलानि। शाद्वलानि च नीलानि। गन्धवन्ति वनानि च। गन्धवन्ति वनानि च। गण्डवन्ति च मध्येन। गण्डवन्ति च मध्येन। जगामनगवन्ति च। जगामनगवन्ति च। गण्डवन्ति च मध्येन। गण्डवन्ति च मध्येन। जगामनगवन्ति च। जगामनगवन्ति च। शाद्वलानि च नीलानि। गन्धवन्ति वनानि च। गण्डवन्ति च मध्येन। जगामनगवन्ति च। शैलांश्च तरुभिश्छन्नान्। शैलांश्च तरुभिश्छन्नान्। वनराजीश्च पुष्पिताः। वनराजीश्च पुष्पिताः। शैलांश्च तरुभिश्छन्नान्। शैलांश्च तरुभिश्छन्नान्। वनराजीश्च पुष्पिताः। वनराजीश्च पुष्पिताः। अभिचक्राम तेजस्वी। अभिचक्राम तेजस्वी। हनुमान् प्लवगर्षभः। हनुमान् प्लवगर्षभः। अभिचक्राम तेजस्वी। अभिचक्राम तेजस्वी। हनुमान् प्लवगर्षभः। हनुमान् प्लवगर्षभः। शैलांश्च तरुभिश्छन्नान्। वनराजीश्च पुष्पिताः। अभिचक्राम तेजस्वी। हनुमान् प्लवगर्षभः। स तस्मिन्नचले तिष्ठन्। स तस्मिन्नचले तिष्ठन्। वनानि उपवनानि च। वनानि उपवनानि च। स तस्मिन्नचले तिष्ठन्। स तस्मिन्नचले तिष्ठन्। वनानि उपवनानि च। वनानि उपवनानि च। स नगाग्रे स्थितां लङ्कां। स नगाग्रे स्थितां लङ्कां। ददर्श पवनात्मजः। ददर्श पवनात्मजः। स नगाग्रे स्थितां लङ्कां। स नगाग्रे स्थितां लङ्कां। ददर्श पवनात्मजः। ददर्श पवनात्मजः। स तस्मिन्नचले तिष्ठन्। वनानि उपवनानि च। स नगाग्रे स्थितां लङ्कां। ददर्श पवनात्मजः। सरलान् कर्णिकारांश्च। सरलान् कर्णिकारांश्च। खर्जूरांश्च सुपुष्पितान्। खर्जूरांश्च सुपुष्पितान्। सरलान् कर्णिकारांश्च। सरलान् कर्णिकारांश्च। खर्जूरांश्च सुपुष्पितान्। खर्जूरांश्च सुपुष्पितान्। प्रियालान् मुचुलिन्दांश्च। प्रियालान् मुचुलिन्दांश्च। कुटजान् केतकानपि। कुटजान् केतकानपि। प्रियालान् मुचुलिन्दांश्च। प्रियालान् मुचुलिन्दांश्च। कुटजान् केतकानपि। कुटजान् केतकानपि। सरलान् कर्णिकारांश्च। खर्जूरांश्च सुपुष्पितान्। प्रियालान् मुचुलिन्दांश्च। कुटजान् केतकानपि। प्रियङ्गून् गन्धपूर्णाश्च। प्रियङ्गून् गन्धपूर्णाश्च। नीपान् सप्तछदांस्तथा। नीपान् सप्तछदांस्तथा। प्रियङ्गून् गन्धपूर्णाश्च। प्रियङ्गून् गन्धपूर्णाश्च। नीपान् सप्तछदांस्तथा। नीपान् सप्तछदांस्तथा। असनान् कोविदारांश्च। असनान् कोविदारांश्च। करवीरांश्च पुष्पितान्। करवीरांश्च पुष्पितान्। असनान् कोविदारांश्च। असनान् कोविदारांश्च। करवीरांश्च पुष्पितान्। करवीरांश्च पुष्पितान्। प्रियङ्गून् गन्धपूर्णांश्च। नीपान् सप्तछदांस्तथा। असनान् कोविदारांश्च। करवीरांश्च पुष्पितान्। पुष्पभारनिबद्धांश्च। पुष्पभारनिबद्धांश्च। तथा मुकुलितानपि। तथा मुकुलितानपि। पुष्पभारनिबद्धांश्च। पुष्पभारनिबद्धांश्च। तथा मुकुलितानपि। तथा मुकुलितानपि। पादपान् विहगाकीर्णान्। पादपान् विहगाकीर्णान्। पवनाधूतमस्तकान्। पवनाधूतमस्तकान्। पादपान् विहगाकीर्णान्। पादपान् विहगाकीर्णान्। पवनाधूतमस्तकान्। पवनाधूतमस्तकान्। पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनादूतमस्तकान् हंसकारण्डवाकीर्णा हंसकारण्डवाकीर्णा वापिः पद्मोत्पलायुताः वापिः पद्मोत्पलायुताः हंसकारण्डवाकीर्णा हंसकारण्डवाकीर्णा वापि पद्मोत्पलायुताः वापि पद्मोत्पलायुताः आक्रीडान् विविधान् रम्यान् आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् विविधांश्च जलाशयान् आक्रीडान् विविधान् रम्यान् आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् विविधांश्च जलाशयान् हंसकारण्डवाकीर्णा वापि पद्मोत्पलायुताः आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सन्ततान् विविधैर्वृक्षैः सर्वतु फलपुष्पितैः सर्वतु फलपुष्पितैः सन्ततान् विविधैर्वृक्षैः सन्ततान् विविधैर्वृक्षैः सर्वतु फलपुष्पितैः सर्वतु फलपुष्पितैः उद्यानानि च रम्याणि उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः ददर्श कपिकुञ्जरः उद्यानानि च रम्याणि उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः ददर्श कपिकुञ्जरः सन्ततान् विविधैर्वृक्षैः सर्वतो फलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः समासाद्य च लक्ष्मीवान् समासाद्य च लक्ष्मीवान् लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् समासाद्य च लक्ष्मीवान् समासाद्य च लक्ष्मीवान् लङ्कां रावणपालिताम् लङ्कां रावणपालिताम् परिकाभिः स पद्माभिः परिकाभिः स पद्माभिः सोत्पलाभिरलङ्कृताम् सोत्पलाभिरलङ्कृताम् परिकाभिः स पद्माभिः परिकाभिः स पद्माभिः सोत्पलाभिरलङ्कृताम् सोत्पलाभिरलङ्कृताम् समासाद्य च लक्ष्मीवान् लङ्कां रावणपालिताम् परिकाभिः स पद्माभिः सोत्पलाभिरलङ्कृताम् सीतापहरणात्तेन सीतापहरणात्तेन रावणेन सुरक्षिताम् रावणेन सुरक्षिताम् सीतापहरणात्तेन सीतापहरणात्तेन रावणेन सुरक्षिताम् रावणेन सुरक्षिताम् समन्ताद्विचरद्भिश्च समन्ताद्विचरद्भिश्च राक्षसैः कामरूपिभिः राक्षसैः कामरूपिभिः समन्ताद्विचरद्भिश्च समन्ताद्विचरद्भिश्च राक्षसैः कामरूपिभिः राक्षसैः कामरूपिभिः सीतापहरणात्तेन रावणेन सुरक्षिताम् समन्ताद्विचरद्भिश्च राक्षसैः कामरूपिभिः काञ्चनेनावृतां रम्यां काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं प्राकारेण महापुरीं काञ्चनेनावृतां रम्यां काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं प्राकारेण महापुरीं गृहैश्च ग्रहसङ्काशैः गृहैश्च ग्रहसङ्काशैः शारदाम्बुदसन्निभैः शारदाम्बुदसन्निभैः गृहैश्च ग्रहसङ्काशैः गृहैश्च ग्रहसङ्काशैः शारदाम्बुदसन्निभैः शारदाम्बुदसन्निभैः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहैश्च ग्रहसङ्काशैः शारदाम्बुदसन्निभैः पाण्डराभिरलङ्कृताम्। पाण्डराभिप्रतोलीभिः पाण्डराभिप्रतोलीभिः उच्छाभिरभिसंवृताम् उच्छाभिरभिसंवृताम् पाण्डराभिप्रतोलीभिः पाण्डराभिप्रतोलीभिः उच्छाभिरभिसंवृताम् उच्छाभिरभिसंवृताम् अट्टालकशताकीर्णाम् अट्टालकशताकीर्णाम् पताकाध्वजमालिनीम् पताकाध्वजमालिनीम् अट्टालकशताकीर्णाम् अट्टालकशताकीर्णाम् पताकाध्वजमालिनीम् पताकाध्वजमालिनीम् पाण्डराभिप्रतोलीभिः उच्चाभिरभिसंवृताम् अट्टालकशताकीर्णाम् पताकाध्वजमालिनीम् तोरणैर्काञ्चनैर्दीप्ताम् तोरणैर्काञ्चनैर्दीप्ताम् लतापङ्क्तिविचित्रितैः लतापङ्क्तिविचित्रितैः तोरणैर्काञ्चनैर्दीप्ताम् तोरणैर्काञ्चनैर्दीप्ताम् लतापङ्क्तिविचित्रितैः लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्काम् ददर्श हनुमान् लङ्काम् दिवि देवपुरीमिव दिवि देवपुरीमिव ददर्श हनुमान् लङ्काम् ददर्श हनुमान् लङ्काम् दिवि देवपुरीमिव दिवि देवपुरीमिव तोरणैकाञ्चनैर्दीप्ताम् लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्काम् दिवि देवपुरीमिव गिरिमूर्ध्नि स्थितां लङ्काम् गिरिमूर्ध्नि स्थितां लङ्काम् पाण्डरैर्भवनैः शुभैः पाण्डरैर्भवनैः शुभैः गिरिमूर्ध्नि स्थितां लङ्काम् गिरिमूर्ध्नि स्थितां लङ्काम् पाण्डरैर्भवनैः शुभैः पाण्डरैर्भवनैः शुभैः सददर्श कपिः श्रीमान् सददर्श कपिः श्रीमान् पुरम् आकाशगं यथा पुरम् आकाशगं यथा सददर्श कपिः श्रीमान् सददर्श कपिः श्रीमान् पुरम् आकाशगं यथा पुरम् आकाशगं यथा गिरिमूर्ध्नि स्थितां लङ्काम् पाण्डरैर्भवनैः शुभैः सददर्श कपिः श्रीमान् पुरम् आकाशगं यथा पालितां राक्षसेन्द्रेण पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा निर्मितां विश्वकर्मणा पालितां राक्षसेन्द्रेण पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा निर्मितां विश्वकर्मणा प्लवमानामिवाकाशे प्लवमानामिवाकाशे ददर्श हनुमान् पुरीम् ददर्श हनुमान् पुरीम् प्लवमानामिवाकाशे प्लवमानामिवाकाशे ददर्श हनुमान् पुरीम् ददर्श हनुमान् पुरीम् पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानामिवाकाशे।